గోవింద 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 శ్రీ వెంకటేశ్వర భక్తి ఛానల్ వీక్షిస్తున్నటువంటి అశేష భక్తజన కోటికి రుద్రాభిషేక కార్యక్రమమునకు శుభస్వాగతం. అనేక మంది శివభక్తులు స్వామిని సేవించి అనుగ్రహాన్ని పొందినటువంటి కథలని మనం స్మరించుకుంటూ ఉన్నాం. దక్షిణ దేశంలో పుష్కరము అనేటువంటి ఒకానొక రాజ్యం. ఆ రాజ్యం చాలా చిన్నది. అక్కడ పురాంతకుడు అనేటువంటి రాజుగారు ఆ రాజ్యాన్ని పరిపాలిస్తూ ఉన్నాడు. పూర్వజన్మ వాసన వలన తాను ప్రతినిత్యం శివార్చన గావిస్తూ త్రికాలములయందు ధర్మ పరిపాలన చేస్తూ ప్రజలందరినీ కూడా ధర్మ మార్గం వైపు పయనింపజేస్తూ ప్రతినిత్యం పంచాక్షరిని యథాశక్తిగా జపిస్తూ స్వామిని సేవిస్తూ ఉన్నాడు. అలా అనేక వత్సరాలు జరిపాడు ఆ రాజుగారు. స్వామి దర్శనం కలగలేదని తపిస్తూ ఉంటాడు. ఒకానొక రోజు అతనికి ఇంకా ఏదో విధంగా సరే స్వామిని దర్శనం పొందాలి అనేటువంటి ఉద్దేశం చేత తన కరవాలాన్ని గొంతుకు పెట్టుకున్నాడు. స్వామి ఇంకా నాకు దర్శనం ఇవ్వరా అని చెప్పి. స్వామి ప్రత్యక్షమై నువ్వు త్వరలో చక్రవర్తిత్వాన్ని పొందుతావు అని చెప్పి అనుగ్రహాన్ని ఇచ్చాడు. ఆ తర్వాత కొద్ది రోజులకే ఆ రాజుగారు ఆ ప్రాంతంలో ఉండేటువంటి అన్ని రాజ్యములపైన జయాన్ని పొందాడు. అనంతరం చక్రవర్తిత్వాన్ని పొందాడు. అనేక మంది బ్రాహ్మణోత్తములు విశేషమైనటువంటి కలశముల చేత అతనికి పట్టాభిషేకాన్ని గావించారు. తదనంతరం ఇంకా మరింత భక్తి శ్రద్ధల చేత తాను చేయడంతో పాటుగా శివార్చనని ఆ రాజ్యముల అన్నింటి యందు వ్యాప్తి చెందింపజేశాడు. తద్వారా లోకమంతా కూడా సుభిక్షంగా ఉండింది. ఆ రాజ్యమంతా కూడా. ఆ రాజుగారు చివరికి పరమేశ్వరుడి యొక్క పాదార విందాన్ని చేరుకున్నాడు. ఎంత చక్రవర్తి అయినప్పటికీ కూడా ఆ పరమేశ్వరుడి యొక్క ఆరాధనను మాత్రం ఆయన వదలలేదు. ఆ విధంగా పరమేశ్వరుడి ఆరాధనని పొందినటువంటి చిన్నపాటి రాజుగారు చక్రవర్తిత్వాన్ని పొందటం, అనంతరం మోక్షాన్ని పొందటం కూడా ఈ కథలో మనం తెలుసుకుంటూ ఉన్నాం. మరి సామాన్య భక్తులే కాదు, చక్రవర్తులకు సహితం ఆ పరమేశ్వరుడు అనుగ్రహాన్ని అందించాడు అనేటువంటి విషయాన్ని మనం గ్రహించాలి. అటువంటి పరమేశ్వరుణ్ణి మనం ఆరాధిస్తూ ఈరోజు అభిషేక కార్యక్రమంలో పాల్గొందాం. ఓం నమః శివాయ. ఆగమార్థంతు దేవానాం గమనార్థంతు రక్షసాం గురుఘంటారవం తత్ర దేవతాహ్వానలాంఛనం. శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాన్త్వా గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం.
ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रियवतु श्रीमहासरस्वत्यै नमः। आचम्य ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं हृषीकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अधोक्षराय नमः ओं नारसिंहाय नमः अच्युताय नमः ओं जनार्दनाय ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तो भूतपिशाचाः ये ते भूमिभारकाः ये तेषां विरोधेन ब्रह्मकर्मसमारभे। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात्। ओमापो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः सुवरोम्। मम उपात्तदुरतक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् शुभाभ्यां शुभेभ्युदय मुहूर्ते श्रीमहाशम्भोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयवरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे कृष्णाकावेर्योर्मध्यदेशे तिरुमलतिरुपतिदेवस्थानसञ्चालित श्रीवेङ्कटेश्वर वेदविश्वविद्यालय प्राङ्गणान्तर्गतध्यानारामे श्री उमाबृहदीश्वरस्वामी सन्निधौ समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीविश्वावसुनाम संवत्सरे दक्षिणायने शरदृतौ कार्तिकमासे शुक्लपक्षे त्रयोदश्यान्थौ वासरः इन्दुवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषणविशिष्टायां शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं सङ्कल्पानि पठिद्दाम्। श्री उमा बृहदीश्वर देवतानुग्रहेण श्री उमा बृहदीश्वर देवतानुग्रहेण सर्वेषां भक्तजनानां सकलापन्निवृत्तिपूर्वकं समस्तरोगोपशान्त्यर्थं चिन्तितमनोरथसिद्ध्यर्थं क्षेमस्थैर्य धैर्यवीर्य विजयाभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काममोक्ष पुरुषार्थसिद्ध्यर्थं तिरुमल तिरुपति देवस्थानद्वारा संकल्पितायां कार्तिकमासाभिषेक दीक्षाचर्यायां त्रयोदश दिवसे श्री उमा बृहदीश्वर देवतामुद्दिश्य उमा बृहदीश्वर देवता प्रीत्यर्थं आचार्य मुखेन पुन्यासपूर्वक रुद्राभिषेकं करिष्यामहे। अथातो रुद्रस्नानाभिषेकविधिं व्याख्यास्यामः। आत्मनि देवता स्थापयेतु प्रदर्णे ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कंठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यो तिष्ठेताम् कर्णयोरश्विनो तिष्ठेताम् ललाटे रुद्रास्तिष्ठन्तु मूर्ध्न्यादित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयोः शिवाशङ्करौ तिष्ठेताम् सर्वतो वायुस्तिष्ठतु
ततो बहिः सर्वतोऽग्निर्ज्वालामालापरिवृतस्तिष्ठतु सर्वेष्वङ्गेषु सर्वा देवताः यथास्थानं तिष्ठन्तु मां रक्षन्तु अग्निर्मे वाचिश्रित इति यथा लिङ्गमङ्गानि संवृष्य अग्निर्मे वाचिश्रितः वाग्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रुताः श्रोत्रगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले श्रितः बलगो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः कलशाराधनं करिष्ये कलशस्य मुखे रुद्रः कण्ठे विष्णुः समाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा अर्ग्वेदोधैजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः आकलशेषु धावति पवित्रे परिषिच्यते उक्थैर्यज्ञेषु वर्धते आपो वायुदगं सर्वं विश्वाभूतान्यापः प्राणावा आपः पशवापोन्नवापो मृतमापः सम्राडापो विराडापः स्वराडापश्छन्दागस्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः सुभराप ॐ गङ्गे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेर्योजनेऽस्मिन् सन्निधिं कुरु श्री उमा बृहदीश्वर पूजार्थं कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं च सम्प्रोक्ष्य ॐ सद्यो जातं प्रपद्यामि आसनं समर्पयामि सद्यो जाताय वै नमो नमः पादयोः पाद्यं समर्पयामि भवे भवेनाति भवे भवस्व मां हस्तयोः अर्घ्यं समर्पयामि भवोद्भवाय नमः आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् अथ पञ्चामृतस्नानम् आप्यायस्व समेतुते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गते क्षीरेण स्नपयामि अधिक्रावन्नो अकार्षन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुंशिलारिषत् दध्ना स्नपयामि शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनात्वच्छत्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः आज्येन स्नपयामि मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिमगोरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुना स्नपयामि स्वादुः पवस्व दिव्याय जन्मने स्वादिन्द्राय स्ववीतु नाम्ने
दुर्मित्राय वरुणाय भाजवे बृहस्पतये मधुमाङ्गताभ्यः शर्करयास्मपयामि फलीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चन्त्वगुंहसः लोदकेन स्मपयामि आपोधिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः विशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय चिन्वथा आपो जनयथा जनः अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप् छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निकृतचरमाजामिष्टकायाकुं शतरुद्रीजे जपाभिषेके विनियोगः सकलस्य श्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो अनुष्टुभः तिस्रः पङ्कजः सप्तानुष्टुभो द्वे जगत्यौ परमेश्वर ऋषिः श्री उमा बृहदीश्वर प्रसाद सिद्ध्यर्थे रुद्राभिषेके विनियोगः ओम नमः शंभवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः मजो भवे च दर्शपूर्णमासात्मने तर्जनेभ्यां नमः नमः शंकराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः मयस्कराय च निरूढपशबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः ओम नमः शंभवे च अग्निहोत्रात्मने हृदयाय नमः मयो भवे च दर्शपूर्णमासात्मने सरसे स्वाहा नमः शंकराय च चातुर्मास्यात्मने शिखाली वशटु मयस्कराय च निरूढपशबन्धात्मने कवचारहुं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषटु शिवतराय च सर्वकृत्वात्मने अस्त्राय फटु भूर्भुवस्वरामिति दिग्बन्धः ध्यानम् आपातालनभस्थलान्तभवन ब्रह्माण्डमा विस्फुरतु ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतलोकमीशमनिशं रुद्रानुवाकानुजपन् ध्यायेदीप्सितसिद्धये धृतिपदं विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कंठे कालाः कबर्दाः कलितशशिकलाश्चण्डगोदण्डहस्ताः त्रक्षा रुद्राक्षभूषा प्रणतभजहराः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् शञ्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यातैषः शिवतमा शिवं बभूव ते धनुः शिवाशरव्या यातभतया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीकुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणौतमभ्रुः मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो प्रलयातिनः नमो अस्तु
सहस्राय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम् याश्च देहस्तैषवः पराता भगवो वप अवदत्यधनुस्त्वनु सहस्राक्षशुरे शुभे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यन्धनः कबन्दिनो विशल्यो बाणवागुं उत अनेशन्नस्येष व आभुरस्य निषङ्गतिः या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधाय नादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त्व विश्वतः अथो यगिषुधिस्तवारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशाम् च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पदये नमो नमः सस्पिञ्जराय त्रिशीमते पदीनाम् पदये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पदये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पदये नमो नमो भवस्य हेत्यै जगताम् पदये नमो नमो रुद्राय तथाविने क्षेत्राणाम् पदये नमो नमः सूताय हन्याय वनानाम् पदये नमो नमो रोहिताय स्थपदये वृक्षाणाम् पदये नमो नमो मन्त्रिणे वाणिताय यक्षाणाम् पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पदये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनाम् पदये नमो नमः कृत्स्नवीताय धावते सप्तनाम् पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पदये नमो नमः ककुभाय निषङ्गिने स्तेनानाम् पदये नमो नमो निषङ्गिन इषुधिमते तस्कराणाम् पदये नमो नमो वञ्चते परिवञ्चते स्तायूनाम् पदये नमो नमो निचेरवे परिचरायारण्यानाम् पदये नमो नमः सुकाविभ्यो जिघागुंसद्भ्यो मुष्णताम् पदये नमो नमो सिमभ्यो रक्तञ्जलभ्यः प्रकृन्तानाम् पदये नमो नमः उष्णीषिणे गिरिचराय गुरुञ्चानाम् पदये नमो नमः इषुमभ्यो धन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्तृगुंहरीभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वरुभ्यश्च वो नमो नमो मृगयुभ्यश्वलिभ्यश्च वो नमो नमः श्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कपर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीघ्र्याय च नमः ऊर्म्याय चावस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽप्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चापसार्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो विद्मिने च वचिने च नमः श्रुताय च श्रुतसेनाय च
नमो दुन्दुभ्याय च हरण्याय च नमो दृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वादिधाय च सुधर्मणे च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च चूले वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च रात्याय च नमः शिष्प्याय च फेन्याय च नमः सिगत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगोशिलाय च क्षयणाय च नमः कबन्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमोपगुणमानाय च अभिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ग्राहे अन्धसस्मदे दरिद्रन्नीरलोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी दया नो मृणजीवसे इमानो रुद्राय तमसे कपद्रिने क्षेत्रधीराय प्रभरामहे मतिम् यथानश्रमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननादुरम् मृडानो रुद्रोदनो मयस्कृते क्षेत्रधीराय नमसा विधेमते यच्छञ्चयोश्च मुदरायुजे पिता तदुष्यामतवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकम् मानोक्षन्तमुदमानोक्षितम् मानोऽधीर्कृतरम् मोदमातरम् प्रियामानस्तनुवो रुद्ररीषः मानस्तोके तुनये मान आयुषि मानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीरः विष्णन्तो नमसा विधेमते आरात्ते गोघ्नौ तपोषघ्ने क्षेत्रधीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिचदेव ब्रूह्यथा च नः शर्म यच्छद्विवरहाः सुहिश्रुरङ्गर्तसदयुवानम् मृगन्न भीमोपहत्नुमुग्रम् मृडाय रित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निलपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवध्यस्तनुष्वमीढ्वस्तोकायतनयाय मृगय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्षायुधन्निधाय कृत्यम् वसान आचरपिनाकम् बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृतिः सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् तेषागो सहस्रयोजने वधन्वानि जन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रुतिकण्ठाः शर्वाधः क्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवगो रुद्रा उपश्रुताः ये वृक्षेषु सस्मिञ्जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु क्षिपतो जनानो ये पदाम्पतिरक्षयैलमृदायव्युधः ये तीर्थानि प्रचलन्ति सुखावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविलस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषहस्तेभ्यो प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु देयं विष्मो यश्च नो द्वेष्टितं भोजं
वर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ शान्तिः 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 अग्नः विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पादश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च महाधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च महोजश्च मे सहश्च म आयुश्च मे जला च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोमुषि च मे शरीराणि च मे ज्यैष्ठ्यञ्च महाधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे तुषिश्च मे क्रीडा च मे मोदश्च मे दानं च मे दृश्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिश्च मे गुप्तं च मे गुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे युन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीलं च मे लयश्च मरुदं च मे मृदं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सूर्ता च मे पयश्च मे रसश्च मे ध्रुवं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च महोदीर्घ्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे नं च मे क्षुच्च मे प्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीहाराश्च मे अश्माश्च मे वृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशश्च मे तरुश्च मे श्यामं च मे लोहं च मे अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णपक्ष्यं च मे कृष्णपक्ष्यं च मे ग्राम्याश्च मे पशवारण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे अश्विनौ च महेन्द्रश्च मे मरुदश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अग्निश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मौपागुंश्च मे अन्तर्यामश्च महेन्द्रवायवश्च मे मैत्रावरुणश्च महाश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च महाग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मरुतग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे भरतृतीयाश्च मे माहेन्द्रश्च महादित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे हिग्भश्च मे बलिश्च मे वेदिश्च मे धिष्णियाश्च मे सुरश्च मे तमसाश्च मे ग्रावाश्च मे स्वरवश्च मौपलवाश्च मे धिषणे च मे द्रोणकलशश्च मे वायव्याय च मे बोधभृच्च महाधवय्यश्च महाग्निधरं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे वचदाश्च मे अमृतश्च मे स्वराकारश्च मे अग्निश्च मे घनमश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे नितिश्च मे द्यौश्च मे चक्वरीरङ्गुलयोजश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे गिरिश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतश्च मे होरात्रयोर्वृष्ट्या बृहद्रदन्धरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रिजगश्च मे
भावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्योही च मे पष्ठवाच मे पष्ठोही च मौक्षा च मे वशा च मदशश्च मे देहश्च मे लग्नाञ्च मे धेनुश्च मायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रथमश्चाभिजश्च क्रतुश्च सुरश्च मूर्धा च व्यष्ण्यश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च हिडादेव होर्मणर्यज्ञेर्बृहस्पतिरर्थापदादिशगुंसद्विश्वे देवासो कवाच पृथिवीमातर्मामाहिगुंसेर्मधुमदिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासगुंसुश्रोषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरो न वदन्तु ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो हृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम् उदावृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वौदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराड जायत विराजो अधिपूरुषः स जातो अत्यच्युत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञम् तन्वानाः अवर्धन् पुरुषम् पशुम् तय्यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा यजन्त साध्यादशयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषराज्यम् पशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः न च सामान्यजज्ञिरे छन्दागुंसजज्ञिरे तस्मात् यदुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यदभुः यदिधान्यकल्पयन् मुखं यमस्य कौ बाहु कावोरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूरोदरस्य यद्वैश्यः पद्भ्यागौ शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुर्जायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोऽद्यौ समवर्तत पद्भ्याम् भूमिर्दिशश्रोत्रात् तथा लोकाकुम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदभिलास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सृजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः
तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्यः आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवाः सनुवशे प्रीष्टे लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 जातवेदसे सुनवापसोपमराति यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धन्तु निदात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुं शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओष्टपृथ्वी बहुलान उर्वी भवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदस्सिन्धन्ननावादुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविदा तनूनाम् पुत्रनाजितपुंसहमान उग्रमग्निगो हवेम परमात्सरस्थात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवोदितुरितात्यग्निः प्रज्ञोषिकमेद्योध्वरेषु सनाच्चहोतानुव्यष्टसंसि स्वाञ्चाग्नेतरमम् विप्रेस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरणसञ्चरेम नागस्य पृष्ठमभि संवसारो वैष्णवीम् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् सह नः भवतु सह नौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 హరిహరులకు ప్రియమైన కార్తీక మాసం హరిహరులకు ప్రియమైన కార్తీక మాసం సరిలేని వ్రత పూజలు సలుపుటకవకాశం హరిహరులకు ప్రియమైన కార్తీక మాసం సరిలేని వ్రత పూజలు సలుపుటకవకాశం హరిహరులకు ప్రియమైన కార్తీక మాసం కార్తీక మాసం పవిత్రతకు మరో పేరు ప్రాతస్నానం భవబంధము తొలగజేయు నందాదీపం పవిత్రతకు మరో పేరు ప్రాతస్నానం భవబంధము తొలగజేయు నందాదీపం అశ్వమేధ ఫలమిచ్చే యథాశక్తి దానం అశ్వమేధ ఫలమిచ్చే యథాశక్తి దానం సువర్లోక ప్రాప్తినిచ్చు దామోదర వ్రతము అశ్వమేధ ఫలమిచ్చే యథాశక్తి దానం సువర్లోక ప్రాప్తినిచ్చు దామోదర వ్రతము హరిహరులకు ప్రియమైన కార్తీక మాసం సరిలేని వ్రత పూజలు సలుపుటకవకాశం హరిహరులకు ప్రియమైన కార్తీక మాసం కార్తీక మాసం సంధ్యాకాలపు దీపం సద్గతి నిడు పురాణం వందనీయ గోపూజ వన మహోత్సవం సంధ్యాకాలపు దీపం సద్గతి
సప్తతిమిడు పురాణం వందనీయ గోపూజవన మహోత్సవం విందైన నమక చమక విహిత శివాభిషేకం విందైన నమక చమక విహిత శివాభిషేకం కందువ ద్వాదశి తులసి కళ్యాణం మన భాగ్యం విందైన నమక చమక విహిత శివాభిషేకం కందువ ద్వాదశి తులసి కళ్యాణం మన భాగ్యం హరిహరులకు ప్రియమైన కార్తీక మాసం సరిలేని వ్రత పూజలు సలుపుటకవకాశం హరిహరులకు ప్రియమైన కార్తీక మాసం సరిలేని వ్రత పూజలు సలుపుటకవకాశం హరిహరులకు ప్రియమైన కార్తీక మాసం హరిహరులకు ప్రియమైన కార్తీక మాసం కార్తీక మాసం కార్తీక మాసం వామదేవాయ నమః. స్నానం సమర్పయామి. స్నానానంతరం ఆచమనీయం సమర్పయామి. జ్యేష్ఠాయ నమః. వస్త్రం సమర్పయామి. శ్రేష్ఠాయ నమః. ఉపవీతం సమర్పయామి. రుద్రాయ నమః. ఆభరణాని సమర్పయామి. కాలాయ నమః. గంధం సమర్పయామి. కలవికరణాయ నమః. అక్షతాన్ సమర్పయామి. బలవికరణాయ నమః. బిల్వదళం సమర్పయామి. ఓం భవాయ దేవాయ నమః. ఓం శర్వాయ దేవాయ నమః. ఓం ఈశానాయ దేవాయ నమః. ఓం పశుపతయే దేవాయ నమః. ఓం రుద్రాయ దేవాయ నమః. ఓం ఉగ్రాయ దేవాయ నమః. ఓం భీమాయ దేవాయ నమః. ఓం మహతే దేవాయ నమః. ఓం భవస్య దేవస్య పత్న్యై నమః. ఓం శర్వస్య దేవస్య పత్న్యై నమః. ఓం ఈశానస్య దేవస్య పత్న్యై నమః. ఓం పశుపతే దేవస్య పత్న్యై నమః. ఓం రుద్రస్య దేవస్య పత్న్యై నమః. ఓం ఉగ్రస్య దేవస్య పత్న్యై నమః. ఓం భీమస్య దేవస్య పత్న్యై నమః. ఓం మహతో దేవస్య పత్న్యై నమః. ఓం నిధనపదయే నమః. ఓం నిధనపదాంతికాయ నమః. ఓం ఊర్ధ్వాయ నమః. ఓం ఊర్ధ్వలింగాయ నమః. ఓం హిరణ్యాయ నమః. ఓం హిరణ్యలింగాయ నమః. ఓం సువర్ణాయ నమః. ఓం సువర్ణలింగాయ నమః. ఓం దివ్యాయ నమః. ఓం దివ్యలింగాయ నమః. ఓం భవాయ నమః. ఓం భవలింగాయ నమః. ఓం శర్వాయ నమః. ఓం శర్వలింగాయ నమః. ఓం శివాయ నమః. ఓం శివలింగాయ నమః. ఓం జ్వలాయ నమః. ఓం జ్వలలింగాయ నమః. ఓం ఆత్మాయ నమః. ఓం ఆత్మలింగాయ నమః. ఓం పరమాయ నమః. ఓం పరమలింగాయ నమః. ఏతత్ సోమస్య సూర్యస్య సర్వలింగగ్నో స్థాపయతి పాణిమంత్రం పవిత్రం. ఓం శివాయ నమః. ఓం మహేశ్వరాయ నమః. ఓం శంభవే నమః. ఓం పినాకినే నమః. ఓం శశిశేఖరాయ నమః. ఓం వామదేవాయ నమః. ఓం విరూపాక్షాయ నమః. ఓం కపర్దినే నమః. ఓం నీలలోహితాయ నమః. ఓం శంకరాయ నమః. ఓం శూలపాణజే నమః. ఓం ఖట్వాంగినే నమః. ఓం విష్ణువల్లభాయ నమః. ఓం శిపివిష్టాయ నమః.
ఓం అంబికానాథాయ నమః ఓం శ్రీకంఠాయ నమః ఓం భక్తవత్సలాయ నమః ఓం భవాయ నమః ఓం శర్వాయ నమః ఓం త్రిలోకేశాయ నమః ఓం శృతికంఠాయ నమః ఓం శివాప్రియాయ నమః ఓం ఉగ్రాయ నమః ఓం కపాలినే నమః ఓం కామారజే నమః ఓం అంధకాసురసూదనాయ నమః ఓం గంగాధరాయ నమః ఓం లలాటాక్షాయ నమః ఓం కాలకాలాయ నమః ఓం కృపానిధయే నమః ఓం భీమాయ నమః ఓం పరశుహస్తాయ నమః ఓం మృగపాణజే నమః ఓం జటాధరాయ నమః ఓం కైలాసవాసినే నమః ఓం కవచినే నమః ఓం కఠోరాయ నమః ఓం త్రిపురాంతకాయ నమః ఓం వృషాంకాయ నమః ఓం వృషభారూఢాయ నమః ఓం భస్మోద్ధూళిత విగ్రహాయ నమః ఓం సామప్రియాయ నమః ఓం స్వరమయాయ నమః ఓం త్రయీమూర్తయే నమః ఓం అనీశ్వరాయ నమః ఓం సర్వజ్ఞాయ నమః ఓం పరమాత్మనే నమః ఓం సోమసూర్యాగ్నిలోచనాయ నమః ఓం హవిషే నమః ఓం యజ్ఞమయాయ నమః ఓం సోమాయ నమః ఓం పంచవక్త్రాయ నమః ఓం సదాశివాయ నమః ఓం విశ్వేశ్వరాయ నమః ఓం వీరభద్రాయ నమః ఓం గణనాథాయ నమః ఓం ప్రజాపతయే నమః ఓం హిరణ్యరేతసే నమః ఓం దుర్ధర్షాయ నమః ఓం గిరీశాయ నమః ఓం గిరిశాయ నమః ఓం అనఘాయ నమః ఓం భుజంగభూషణాయ నమః ఓం భర్గాయ నమః ఓం గిరిధన్వనే నమః ఓం గిరిప్రియాయ నమః ఓం కృత్తివాససే నమః ఓం పురారాతజే నమః ఓం భగవతే నమః ఓం ప్రమథాధిపాయ నమః ఓం మృత్యుంజయాయ నమః ఓం సూక్ష్మతనవే నమః ఓం జగద్వ్యాపినే నమః ఓం జగద్గురవే నమః ఓం వ్యోమకేశాయ నమః ఓం మహాసేనజనకాయ నమః ఓం చారువిక్రమాయ నమః ఓం రుద్రాయ నమః ఓం భూతపతయే నమః ఓం స్థానవే నమః ఓం అహిర్బుద్ధియాయ నమః ఓం దిగంబరాయ నమః ఓం అష్టమూర్తయే నమః ఓం అనేకాత్మనే నమః ఓం సాత్వికాయ నమః ఓం శుద్ధవిగ్రహాయ నమః ఓం శాశ్వతాయ నమః ఓం ఖండపరశవే నమః ఓం అజాయ నమః ఓం పాశవిమోచకాయ నమః ఓం మృడాయ నమః ఓం పశుపతయే నమః ఓం దేవాయ నమః ఓం మహాదేవాయ నమః ఓం అవ్యయాయ నమః ఓం హరయే నమః ఓం పూషదంతభిదే నమః ఓం అవ్యగ్రాయ నమః ఓం దక్షాధ్వరహరాయ నమః ఓం హరాయ నమః ఓం భగనేత్రభిదే నమః ఓం అవ్యక్తాయ నమః ఓం సహస్రాక్షాయ నమః ఓం సహస్రపదే నమః ఓం అపవర్గప్రదాయ నమః ఓం అనంతాయ నమః ఓం తారకాయ నమః ఓం పరమేశ్వరాయ నమః శ్రీ ఉమాబృహదీశ్వర స్వామినే నమః నానావిధ పరిమళ పత్ర పుష్పాక్షత పూజా సమర్పయామి బలాయ నమః రూపమాఘ్రాపయామి బలప్రమథనాయ నమః దీపం దర్శయామి ధూపదీపానంతరం ఆచమనీయం సమర్పయామి సర్వభూతదమనాయ నమః నైవేద్యం అమృతోపహారం నివేదయామి ఓం ప్రాణాయ స్వాహ ఓం అపానాయ స్వాహ ఓం జ్ఞానాయ స్వాహ ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ మధ్యే మధ్యే పానీయం సమర్పయామి అమృతాపిధానవసి ఉత్తరాపోషణం సమర్పయామి హస్తో ప్రక్షాళయామి పాదో ప్రక్షాళయామి పునరాచమనీయం సమర్పయామి మనోన్మనాయ నమః తాంబూలం సమర్పయామి తాంబూలచర్వణానంతరం ఆచమనీయం సమర్పయామి అథ నీరాజనం నీరాజనం దర్శయామి నీరాజనానంతరం ఆచమనీయం సమర్పయామి ఓం తత్పురుషాయ
दक्षिणं समर्पयामि पुनः पूजां करिष्ये छत्रमाच्छादयामि चामराभ्यां वीजयामि नृत्यं दर्शयामि गीतं श्रावयामि आन्दोलिकामारोहयामि समस्तराजोपचार देवोपचार भक्त्युपचार शक्त्युपचार पूजा समर्पयामि यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमीश्वरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं महेश्वर यत्पूजितं मया देवा परिपूर्णं तदस्तु ते अनेन लघुन्यासपूर्वकरुद्राभिषेचनेन भगवान् सर्वात्मकः श्री उमाबृहतीश्वरः सुप्रीणातु एतत्फलं परमेश्वरार्पणमस्तु क्षमा प्रार्थना पलकुदां करचरणकृतं वा कर्मवाक्कायजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने अम्बिका प्राणनाथाय महादेवाय मङ्गलम् श्रियक्रान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् नमो